भवानी सरोरुहाक्षी तद्वन्दनाय दुरितोद्धरणोद्यतानि मामेव मातरनिशङ्कलयन्तु मागे यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्तनुवचनाङ्गमानसैः त्वां पुरारिहृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवलतमाशुतङ्गमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यम् भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यम् विद्वस्तितनतपुम्बमुकावसृष्टस्वर्वाणि विमलचारुजलप्लुताङ्गी प्रातर्नमामि जगतां जननीम् अशेषलोकाभिनाथगृहिणी अमृताब्धिपुत्री कमले कमलाक्षवल्लभे त्वं करुणापूरतरहितैकपालैः अवलोकय माम् अकिञ्चनानां प्रथमं पात्रम् अकृत्रिमं दयायाः स्तुवन्ति ये स्तुतिभिरभूरिदर्वहुं त्रयीमयी त्रिभुवनमातरं रमां गुणाधिकगुरुतरभाग्यभागिनः भवन्ति ते भुवि भुवभाविताश्रयाः सुवर्णतारास्तोत्रं यत् शङ्कराचार्यनिर्मितं विसन्दयः पठेदित्यं सखिदेव समो भवेत्। हरे कृष्ण।